इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। अद्य संसदा राज्यसभायाः अनुमोदनेन सह 25,200 ऑनलाइन गेमिंग प्रचार विनियमन विधेयकं पारितम्। विदेशमन्त्री डॉ एस जयशंकरः रशियादेशस्य विदेशमन्त्री सर्गेई लावरोव च मॉस्को नगरे मिलित्वा भारत रशिया द्विपाक्षिक सम्बन्धस्य समग्रस्य समीक्षां च कृत्वा आतंकवादस्य सर्वविध प्रकटीकरणानि च विरुध्य संयुक्तरूपेण युद्धं कर्तुम् उभयपक्षौ संकल्पं च अकुरुताम्। दीपावली छठादि उत्सवेषु यात्रिकाणां सौख्यार्थं 12,000तोऽधिकानि विशेष रेलयानानि चालयितुं रेलमन्त्रालयेन निर्णयः कृतोऽस्ति। अपि च गुजरातप्रदेशे जलप्रलयसदृशवर्षायाः तीव्रता सत्यपि स्थितिः नियन्त्रणाधीना वर्तते। अथ वार्ताः विस्तरेण। अद्य संसदा राज्यसभायाः अनुमोदनेन सह 25,200 ऑनलाइन गेमिंग प्रचार विनियमन विधेयकं पारितम्। अनेन विधेयकेन ई स्पोर्ट्स इति ऑनलाइन सोशल गेम इत्येतयोः प्रचारेण सह ताभ्यां सम्बद्धाः हानिकारक ऑनलाइन धनाधारित क्रीडाः, विज्ञापनानि, वित्तीयव्यवहाराश्च निषिद्धाः भविष्यन्ति। अद्य रूसदेशे विदेशमन्त्री डॉ एस जयशंकरः स्वस्य समकक्षेण सर्गेई लावरोवेन सह वार्ताम् अकरोत्। उद्घाटनभाषणे डॉ जयशंकरः अवदत् यत् एषा सभा राजनैतिक संगतिविषये चर्चां कर्तुं द्विपक्षीय सम्बन्धानां समीक्षां कर्तुं च अवसरभूता अस्ति। सः अवदत् यत् अद्य तयोः सभायाः वैश्विकः प्रसङ्गः उदीयमान भूराजनीतिकस्थितौ परिवर्तमानम् आर्थिक व्यापारिक परिदृश्यम् अधिकतम अनुकूलतानां साधनाय उभयोः देशयोः लक्ष्यानि च सन्तीति। सः विश्वासं प्रकटितवान् यत् अद्यतनः विचारविनिमयः भारत रूस वार्षिक शिखर सम्मेलनं यथासम्भवं परिणामोन्मुखं कर्तुं महत्वपूर्णं योगदानं करिष्यतीति। अद्य लोकसभायाः राज्यसभायाश्च अनिश्चितकालाय स्थगनं जातमस्ति। प्राविट सत्रस्य आरम्भः गतमासस्य 21 दिनाङ्के जातासीत्। लोकसभायां यदा अपराह्णे 12 प्रथमसमागमानन्तरं सभा आरब्धा तदा लोकसभाध्यक्षः ओम बिरलाः अवदत् यत् सत्रेऽस्मिन् 14 सर्वकारीय विधेयकानि प्रस्तुतानि, आहत्य 12 विधेयकानि च अनुमोदितानीति। सः अवदत् यत् ऑपरेशन सिन्दूर इति विषये 2 विशेष चर्चेऽपि जाते। समाप्तिश्च प्रधानमन्त्रिणः नरेन्द्रमोदिनः प्रत्युत्तरेण अभवत्। लोकसभायां भारतस्य अंतरिक्ष कार्यक्रमस्य उपलब्धीनां विषयेऽपि विशेष चर्चा आरब्धेति अध्यक्षः सूचितवान्। सः अवदत् यत् अस्य सत्रस्य कार्यसूच्याम् आहत्य 19,400 ताराङ्कितप्रश्नाः समाविष्टाः आसन्, परन्तु निरन्तर पूर्वनियोजितव्यवधानैः केवलं 55 प्रश्नाः एव मौखिक उत्तरार्थं गृहीताः। जिस तरीके से सदन के अंदर, सदन के परिसर में तख्तियां लेकर नियोजित गतिरोध किया जा रहा है, ये हमारी संसद की परंपराएं नहीं रही है। और विशेष रूप से इस सत्र में जिस भाषा का आचरण किया गया, जिस तरीके की नारेबाजी की गई, ये सदन की मर्यादाओं के अनुरूप नहीं है। हमारी कोशिश होनी चाहिए कि हम संसद के अंदर गरिमापूर्ण चर्चा करें। अध्यक्षः अवदत् यत् अस्मिन् सत्रे यादृशाः भाषाव्यवहारादयः दृष्टाः संसदः गौरवानुरूपं नासन्नीति। श्री बिर्लावर्यः अधोरेखितवान् यत् संसदीयायाः मर्यादायाः रक्षणाय योगदानं सदस्यानां सामूहिकं दायित्वमस्तीति। राज्यसभायाम् अपराह्णे 2 प्रथमस्थगनानन्तरं यदा सभा पुनः सम्मिलिता तदा विपक्षदलानि SIR इति विषयमवलम्ब्य घोषोच्चारण कर्तुम् आरभन्त। उपसभापतिः हरिवंशः विरोधं कुर्वतः सदस्यान् सभायाः कार्यसम्पादनाय आग्रहम् अकरोत्। कोलाहलमध्ये संविधानस्य 63 संशोधनं विधेयकं
20-25 इति केन्द्रशासितराज्यानां शासनस्य संशोधनात्मक विधेयकं 20-25 जम्मूकश्मीरस्य पुनर्गठनस्य संशोधनात्मकं विधेयं 20-25 राज्यसभायाः निरीक्षणार्थं संयुक्त समितिम् उद्दिश्य प्रेषितानीति सन्ति। संसदा ऑनलाइन गेमिंग इत्यस्य प्रचार विनियमन विधेयकं 20-25 अपि स्वीकृतम्। अद्य राज्यसभया च अनुमोदितम्। राज्यसभायां विपक्षस्य नेता मल्लिकार्जुन खड़गे इत्यनेन आरोपः कृतः यत् विपक्षस्य सदस्याः स्वविषयेषु वक्तुं नानुमन्यन्ते इति। संसदीय कार्यमन्त्री किरेन रिजिजू इत्येषश्च तस्य व्याख्यायाः विरोधं कृत्वा उक्तवान् यत् पीठस्योपरि आक्षेपः समीचीनः नास्तीति। सः अवदत् यत् अध्यक्षः प्रत्येकं सदस्याय वक्तव्यावसरः अयच्छत्, परन्तु विपक्षस्य सांसदाः प्रासंगिकविषये न उक्तवन्तः इति। सः अवदत् इति सम्पूर्णे प्राविट सत्रे विपक्षस्य सांसदाः अध्यक्षेण सह सहयोगं न कृतवन्तः इति। अपराह्ने प्राय 2:30 द्वितीय स्थगनानन्तरं यदा सभा पुनः समारब्धा तदा प्राविट सत्रकाले विपक्षस्य सांसदैः कृतव्यवधानविषये उपसभापतिः असन्तोषं प्रकटितवान्। सः अवदत् यत् सभायां केवलं सपादैक-40 होराः एव कार्यम् अभवत्। सत्रस्य उत्पादकता च 40% न्यूनतमा आसीत्। पश्चात् सः सभाम् अनिर्दिष्टकालाय स्थगितवान्। 18 notices have been received today on 4 different subjects under Rule 6(7). Since none of these notices received today are in adherence to the requirement of the rules, I am not admitting any of the notices. Please. आप नहीं चाहते 0 hour चलाना। The house is adjourned to meet at 2 p.m. संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। दीपावली छठादि उत्सवेषु यात्रिकाणां सौख्यार्थं 12,000तोऽधिकानि विशेष रेलयानानि चालयितुं रेलमन्त्रालयेन निर्णयः कृतोऽस्ति। अद्य नवदेहल्यां पत्रकारसम्मेलनं सम्बोधयन् रेलमन्त्री अश्विनी वैष्णवः अघोषयत् यत् अक्टोबर मासस्य 13 दिनाङ्कात् 26 दिनाङ्कपर्यन्तं यात्रां कुर्वन्तः 17 नवेम्बर दिनाङ्कतः 1 डिसेम्बर दिनाङ्कपर्यन्तं च पुनरागमनयात्रां कुर्वन्तः यात्रिकाणां कृते पुनरागमनचिटिकायां 20% न्यूनव्ययं दातव्यं भविष्यतीति। प्रधानमन्त्री नरेन्द्र मोदी श्वः बिहार पश्चिमबंगयोः यात्रायां भविष्यति। यात्रावधौ प्रधानमन्त्री गयानगरे प्रायः 13,000 कोटि रूप्यकाणां बहुविध विकास परियोजनानां शिलान्यासम् उद्घाटनं च करिष्यति। पश्चिमबंगस्य प्रवासे श्रीमोदी 52 कोटि रूप्यकाणां बहुविध विकास परियोजनानां शिलान्यासम् उद्घाटनं च करिष्यति। सः कोलकातानगरे नवनिर्मित मेट्रो रेल सेवामपि हरितध्वज प्रदर्शनपूर्वकं समारप्स्यति। यात्राविषये भाषमाणः प्रधानमन्त्री उक्तवान् यत् पश्चिमबंगराज्यं भाजपायाः विकासकार्यसूच्यां प्राथम्येन वर्तते। सामाजिक प्रसारमाध्यमे श्रीमोदी अवदत् यत् प्रतिदिनं राज्ये तृणमूल कांग्रेस दलं विरुध्य जनाक्रोशः निरन्तरं वर्धमानः अस्तीति। प्रधानमन्त्री अवदत् यत् अहं कोलकातानगरे श्रमिकसभामपि करिष्यामीति। रक्षामन्त्री राजनाथ सिंहः अद्य नवदेहल्यां ग्रुप कैप्टन शुभांशु शुक्लेन सह मिलितवान्। श्रीसिंहः तस्य उपलब्ध्यै ग्रुप कैप्टन शुक्लाय अभिनन्दनपूर्वकं वर्धापनानि अयच्छत्। यूक्रेन देशस्य वायुदलेन अद्य प्रकाशितं यत् रशिया देशेन अस्मिन् वर्षे बृहत्तमं वायु आक्रमणं कृतमिति। रात्रौ 74,500 ड्रोनाक्रमणं 40 प्रक्षेपास्त्राणि च यूक्रेन देशस्योपरि प्रक्षिप्ताः इति तस्य आरोपः अस्ति। एतेषु आक्रमणेषु अधिकतया देशस्य पश्चिमप्रदेशाः लक्ष्यीकृताः। अधिकारिणां मतानुसारम् आक्रमणेषु न्यूनातिन्यूनम् 1 जनः मृतः, अपरत्र 15 जनाश्च व्रणिताः जाताः इति। वोलोदिमीर जेलेन्स्की आक्रमणस्य निन्दां कुर्वन् अवदत् यत् मॉस्को इत्यनेन युद्धस्य समाप्त्यर्थं सार्थक वार्तालापस्य लक्षणानि अद्यापि न प्रदर्शनानीति। गुजरातप्रदेशे जलप्रलयसदृशवर्षायाः तीव्रता सत्यपि स्थितिः नियन्त्रणाधीना वर्तते। सौराष्ट्रप्रदेशस्य कतिपयेषु तटीय जनपदेषु जूनागढ़, गिर सोमनाथः, देवभूमि, द्वारकादिषु परिस्थितिः अद्यापि गभीरा वर्तते। विगत दिनेषु अत्यधिकवृष्ट्या जूनागढ़, गिर सोमनाथ, पोरबन्दर जनपदानाम् अनेकेषु ग्रामीणक्षेत्रेषु तीव्रः जलाप्लावः जातः, येन सामान्यजीवनम् अवरुद्धम्, आवश्यकसेवाश्च बाधिताः अजायन् इति।
इति वार्ताः।